श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः सर्गम् ऐति एलोकङ्ग् एम्बति ओन् मुदल् तृणवद्भाषितं तासां गणयामास जानकी तर्जितं च तदा तासां सीतां प्राप्य निरर्थकं वृथा गर्जितनिश्चेष्ट राक्षस्य पिशिताशनाः रावणाय शशंसुस्थाः सीता व्यवसितं महत् ततस्तसहिता सर्वा विहता निरुद्यमाः परिक्षिप्य समन्तातां निद्रावशमुपागताः तासु चैव प्रसुप्तासु सीता भर्तृहिते रता विलप्य करुणं दीना प्रशुशोच सुदुःखिता तासां समुत्थाय त्रिझटा वाक्यमब्रवीत् आत्मानं खादत क्षिप्रं न सीता विनशिष्यति जनकस्यात्मजा सा स्नुषा दशरथस्य च स्वप्नो ह्यत्या मया दृष्ट्वा दारुणारो च विनाशाय भर्तुरस्य जयाय च अलमस्मान् परित्रातुं राघवात् राक्षसी एतद्धि मम रोचते यस्या ह्येवंविधः स्वप्नो दुःखितौ यः प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता सुखमाप्नोत्यनुत्तमं प्रणिपाद प्रसन्ना हि अलमेष परित्रातुं राक्षस्यो ततः सा ह्रीमती बाला भर्तुर्विजय हर्षिता अवोचत्यदि तत्तत्यं भवेयं शरणं हि वः तां चाहं तादृशीं दृष्ट्वा सीताया दारुणां दशां चिन्तयामास विक्रान्ता न च मे निर्वृतं मनः सम्भाषणार्थं च मया जानक्याश्चिन्तितो विधिः इक्ष्वाकूनां हि वंशस्तु ततो मम पुरस्कृतः श्रुत्वा तु गतितां वाचं राजर्षिगणपूजितां प्रत्यभाषतमां देवि बाष्पैः पिहितलोचनां कस्त्वं केन कथं चेह प्राप्तो वानरपुङ्गव काचरामेन ते प्रीतिः तन्मेषंसितुमर्हसि तस्यास्तद्वचनम् श्रुत्वा ह्यहम् अभ्यभ्रवं वचः देवी रामस्य भर्तुस्ते सहायो भीमविक्रमः सुग्रीवो नाम विक्रान्तो वानरेन्द्रो महाबलः तस्य मां विद्धिभृत्यं त्वं हनुमन्तमिहा गतं प्रेषितस्तुभ्यं रामेण क्लिष्टकर्मणा इदं च पुरुषव्याघ्रः श्रीमान्दाशरति स्वया अङ्गुलीयमभिज्ञानम् अदातुभ्यं यशस्विनी तदिच्छामि त्वया ज्ञप्तं देवी किं करवाण्यः रामलक्ष्मणयोः पार्श्वं नयामि त्वां किमुत्तरम् एतच्छ्रुत्वा विदित्वा च सीता जनकनन्दिनी आहरावणमुत्साद्य राघवो मां नयत्विति प्रणम्य शिरसा देवीम् अहमार्यामनिन्दिता राघवस्य मनोह्लादम् अभिज्ञानं मयाचिषम् अथ मामब्रवीत्सीता गृह्यतामयमुत्तमः मणिर्ये न महाबाहु रामस्त्वां बहु मन्यते इत्युक्त्वा तु वरारोह मणिप्रवरमद्भुतं प्रायच्छत्परमोद्विग्ना वाचा मां सन्धिदेशः ततस्तस्यै राजपुत्रै समाहितः प्रदक्षिणं परिक्रामन् इहाव्युद्गतमानसः उत्तरं पुनरेवेदं निश्चित्या मनसा तया हनुमन्मम वृत्तान्तं वक्तुमर्हसि राघवे यथाश्रुत्वैव न चिरात् तावुभौ रामलक्ष्मणौ सुग्रीवसहितौ वीरौ उपेयातां तथा कुरु यद्यन् यथा भवेदेतत् द्वौ मासौ जीवितं मम न मां द्रक्ष्यति कौकुस्तो म्रिये साकमनातवत् तच्छ्रुत्वा करुणं वाक्यं क्रोधो मामभ्यवर्तत उत्तरं च मया दृष्टं कार्यशेषम् अनन्तरं ततो वर्धमेकायः तदा पर्वतसन्निभ युद्धकाङ्क्षी वनं तच्च विनाशयितुमारभे तद्भग्नं वनषण्डं तु भ्रान्तत्रस्तं मृगद्विजं प्रतिबुद्धा राक्षस्यो विकृता मां च दृष्ट्वा वने तस्मिन् समागम्य ततस्ततः ताः समभ्यागता क्षिप्रं